तां गुरु माहिषा पुरुषं जगतः सीवेन वत्सा त्वयाङ्घ्रि शान्ता वदामसि यथा न सर्वमित्वां सुमनं असुतः अद्य अचित्रकां प्रथमो देव्यो अभिषेषं ऐषा सर्वाणः सर्वाश्च यातो धान्यो धराजि प्राशुरः असो यतास्त्रो अरुणः उतं भुग्रा सुमङ्गलं ये च न रुद्रा अवितो दीक्षु श्रितां सहस्राक्षो वेदां भेदा इमिः असौ यो सर्पति नीलग्रीवो विरोहितां उदैनां गोपा सन्तुष्टां स्वादिष्टां स्वादिष्टो मिथ्यामि ॐ नमो अस्तु नीलग्रीवायां सहस्राक्ष मेरुढे अथो यः अस्य शतमानोऽहं तेभ्यो करं नमः पञ्चमतं धनवन्तः मामित्वाम् अर्चनात् यास्ते हस्तं ईश्वै परां तां भगवो वपः वेगधर्णो करदर्पिणो विशालो मानवान् कुतः अनीशनस्य यां विश्वं याभिरस्य निम्याथ ॐ याति हेति मेरुधां अस्ति बभुव ते धनु तया अस्मितां परिभुजा परिते धनवन्तो हेति अस्मानां कीर्तां विश्वतः अथो यः ईश्वी अधिवासरे अस्मिनं देतमा अत्वस्तं धनुश्च सहस्राक्ष सदीसुदे निश्यः सल्यानां मुखां शिवोणां सुमणां भव नमस्वते आयुध आप्त्यान्ति कृष्णवे उभा भयामुतां ते नमो बाहुभ्यां तव धनवन्तये ॐ मानो महामानो मानो अभ्रकं मानो ओन्तक्षरे मानो उक्षिता मानो